अष्टमः सर्गः। स तस्य मध्ये भवनस्य संस्थितो महद्विमानं मणिरत्नचित्रितम् प्रतप्तजाम्बूनदजालकृत्रिमम् ददर्श धीमान् पवनात्मजः कपिः। तदप्रमेयप्रतिकारकृत्रिमम् कृतं स्वयं साध्विति विश्वकर्मणा दिवं गते वायुपथे प्रतिष्ठितम् व्यराजतादित्यपथस्य लक्ष्मतत्। न तत्र किञ्चिन्न कृतं प्रयत्नतो न तत्र किञ्चिन्न महार्घरत्नवत्। न ते विशेषा नियताः सुरेष्वपि न तत्र किञ्चिन्न महाविशेषवत्। तपः समाधानपराक्रमार्जितम् मनः समाधानविचारचारिणम् अनेकसंस्थानविशेषनिर्मितम् ततस्ततस्तुल्यविशेषनिर्मितम् मनः समाधाय तु शीघ्रगामिनम् दुरासदं मारुततुल्यगामिनम् महात्मनां पुण्यकृतां महर्धिनां यशस्विनामग्र्यमुदामिवालयम्। विशेषमालम्ब्य विशेषसंस्थितम् विचित्रकूटं बहुकूटमण्डितम् मनोभिरामं शरदिन्दुनिर्मलम् विचित्रकूटं शिखरं गिरेर्यथा वहन्ति यत्कुण्डलशोभितानना महाशना व्योमचरा निशाचराः विवृत्तविध्वस्तविशाललोचना महाजवाभूतगणा सहस्रशः वसन्तपुष्पोत्करचारुदर्शनम् वसन्तमासादपि चारुदर्शनम् सपुष्पकं तत्र विमानमुत्तमम् ददर्श तद्वानरवीरसत्तमः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे अष्टमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेय महाराज की जय।